अथ ऋग्वेदे तृतीयाष्टके सप्तमोऽध्यायः। ऋभुभ्यो दूतमिव वाचमिष्य उपस्थिरेष्वैतरीन्द्रेणुमीळे ये वातजूतास्तरणिभिरेवैः परिद्याम् सद्यो अपसो बभूवुः। यदा रमक्रन् ऋभवः पितृभ्याम् परिविष्टे वेषणादंसनाभिः आदिदेवानामुपसख्यमाजन्धीरासः पुष्टिमवहन्मनायै पुनर्ये चक्रुः पितरायुवानासनायूपेव चरणाशयाना ते वाजो विभ्वाम् ऋभुरिन्द्रवन्तो मदुप्सरसो नोवन्तु यज्ञम्। यत्संवत्समृभवो गामरक्षन् यत्संवत्समृभवो मा अविंशन् यत्संवत्समभरन् भासो अस्यास्ताभिश्रमेभिरमृतत्वमाशुः। ज्येष्ठ आहचमसाद्वा करेति कृणवामेत्याह करिष्ठ आह चतुरस्करेति त्वष्टर्भवस्तत्पनयद्वचो वः। सत्यमोचुर्नर एवाहि चक्रुरनुस्वधामृभवो जग्मुरेताम् विभ्राजमानाम् शमसाङ्ग एवावेन त्वष्टा चतुरो ददृश्वान्। द्वादशद्योन्यदगोह्यस्यातिथ्येरणम् ऋभवः ससन्ताः सुक्षेत्रा आकृण्वन्ननयन्त सिन्धोन्धन्वादिष्ठन्नोषधीर्निम्नमापाः। रथं ये चक्रुः सुरतम् नरेष्ठां ये धेनुम् विश्वजुवम् विश्वरूपाम् त आतक्षन्तृभवो रयिन्नः स्वपसः सुहस्ताः। अपोह्ये एषामजुषन्त देवा अभिक्रत्वा मनसादीध्यानाः। वाजो देवानामभवत्सु कर्मेन्द्रस्य ऋभुक्षा वरुणस्य विभ्वा। ये हरे मेधयोक्थामदन्त इन्द्राय चक्रुः सुयुजाये अश्वाः। ते राजस्पोषन्द्रविणान्यस्मे धत्तर्भवः क्षेमयन्तो न मित्रम्। इदाह्नः पीतिमुत वो मदन्धुर्न ऋते श्रान्तस्य सख्याय देवाः। ते नूनमस्मे ऋभवो वसूनि तृतीये अस्मिन् सवने दधात। ऋभुर्विभ्वावाज इन्द्रो नो अच्छेमं यज्ञम् रत्नधेयोपयात। इदा हि वोऽधिषणा देव्यह्नामधा प्रीतिम् सम्मदाः अग्मदावः। विदानासो जन्मनो वाजरत्ना उत ऋतुभिर्भवो मादयध्वम्। सम्भो मदा अग्मत सम्पुरन्भिः सुवीरामस्मे रयिमेरयध्वम्। अयम् वो यज्ञर्भवो कार्यमामनुष्मत्प्रतिवो दधिर्धे। प्रवोच्छाजुषाणासो अस्थुरभूत विश्वे अग्र्योतमाजाः। अभूदुवो विधते रत्नधेयमिदानरो दाशुषे मर्त्याय। पिबत वाजाऋभवो ददेवो महि तृतीयम् सवनम् मदाय। आवाजाजातोपनर्भुक्षा महो नरो द्रविणसो गृणानाः। आवः पीतयोऽभिपित्रे अह्नामिमा अस्तन्नवस्व इवग्मन्। आनपातश्रवसो यातनोपेमं यज्ञम् नमसा हूयमानाः। सजोषसः सूरयो यस्य च स्थमध्वः पातरत्नधा इन्द्रवन्तः। सजोषा इन्द्रवरुणेन सोमम् सजोषाः पाहि गिर्वणो मरुद्भिः। अग्रेपाभिर्ऋतुपाभिः सजोषाग्नास्पत्नीभिरत्नधाभिः सजोषाः। सजोषस आदित्यैर्मादयध्वम् सजोषस ऋभवः पर्वतेभिः। सजोषसो दैव्येन सवित्रा सजोषसः सिन्धुभिरत्नधेभिः। ये अश्विना ये पितराज ऊती धेनुम् ततक्षुर्भवो ये अश्वाः। ये अंसत्राजरथग्रोदसी ये विभ्वो नरस्वपत्यानि चक्रुः। ये गोमन्तम् वाजवन्तम् सुवीरम् रयिन्धत्थ वसुमन्तम् पुरुक्षम्। ते अग्रे पार्भवो मन्दसाना अस्मे दत्त ये च रातिम् गृणन्ति। नापाभूतनवोऽतीतृषामानिश्यस्तार्भवो यज्ञे अस्मिन्। समिन्द्रेण मदसं मरुद्भिः सम्राजभिरत्नधेयाय देवाः। इहोपयातशवसो न पातः सौधन्वनार्भवो मापभूत। अस्मिन् हि वः सवने रत्नधेयङ्गमन्विन्द्रमनुवो मदासः। आगन्द्रुभूणामिह रत्नधेयमभूत् सोमस्य सुषुतस्य पीतिः। सुकृत्यया यत्स्वपस्यया चङ्गेकम् विचक्रचमसञ्चतुर्धा व्यकृणोत चमसञ्चतुर्धा सखे विशिक्षेत्यब्रवीत। अथैतवाजा अमृतस्य पन्थाङ्गणम् देवानामृभवः सुहस्ताः। किम् मयस्विच्चमस एष आसजम् काव्येन चतुरो विचक्र। अथासुनुध्वम् सवनम् मदाय पातर्भवो मधुनः सोम्यस्य। शच्या कर्तपितरायुवानाशच्या कर्तदमसम् देवपानम्। शच्या हरिधनुतरावतष्टेन्द्रवाहावृभवो वाजरत्नाः। यो वः सुनोत्यभिपित्वे अह्नाम् तीव्रम् वाजासः सवनम् मदाय। तस्मै रजिमृभवः सर्ववीरमातक्षतवृषणो मन्दसानाः। प्रातः सुतमपि वो हर्यश्वमाध्यन्दिनम् सवनम् केवलम् ते। समृभुभिः पिबस्वरत्नधेभिः सखीं इन्द्रचकृषे सुकृत्या। ये देवासो अभवता सुकृत्या श्येना इवेदधि दिवि निषेद। ते रत्नम् धादशवसो नपातः सौधन्वना अभवतामृता आसः। यत्तृतीयम् सवनम् रत्नधेयमकृणुध्वम् स्वपस्या सुहस्ताः। तदृभवः परिषिक्तम् व एतत्सम्मदेभिरिन्द्रियेभिः पिबध्वम्। अनश्वो जातो अनभीषुरुक्थ्यो रथस्त्रिचक्रः परिवर्तते रजाः। महत्तद्वो देव्यस्य प्रवाचनन्द्यामृभवः पृथिवी यच्च पुष्यथ। रथं ये चक्रुः सुरतम् सुचेतसो विह्वरन्तम् मनसस्वरिध्यया। ताङ्गून्वा अस्य सवनस्य पीतय आवो वाजार्भवो वेदयामसि। तद्वो वाजार्भवः सुप्रवाचनम् देवेषु विभ्वो अभवन्महित्वनम्। जिव्रेयत्सन्ता पितरा सनाजुरा पुनर्युवानाचरथायतक्षथ। एकम् विचक्रतमसञ्चतुर्वजम् निश्चर्मणो गामरिणीतधीतिभिः। अथा देवेष्वमृतत्वमानशुश्रुष्टिवादार्भवस्तद्व उक्थ्यम्। ऋभुतो रजिः प्रथमश्रवस्तमो वाजश्रुता सोऽयमजीजनन्नराः। बिभ्वदष्टो विदथेषु प्रवाच्योऽयम् देवासोऽवथा स विचर्षणिः। स वाज्यर्वासऋषिर्वचस्य यासशूरो अस्तापृतनासु दुष्टराः। स रायस्पोषम् स सुवीर्यम् दधेयम् वाजो विभ्वाम् ऋभवोऽयमाविशो। श्रेष्ठम् वः पेशो अधिधायिदर्शतम् स्तोमो वाजार्भवस्तम् जुजुष्टन। धीरासोहिष्ठा कवयो विपश्चितस्तान्व एना ब्रह्मणा वेदयामसि। योजमस्मभ्यम् धिषणाभ्यस्परि विद्वांसो विश्वानर्याणि भोजना। युवन्तम् वाजम् वृषजुष्ममुत्तममानो रयिमृभवस्तक्षतामयाः। इह प्रजामिह रयिम् रराणा इह श्रवो वीरवत्तक्षतानः। येन वयम् चितयेमात्यन्यान्तम् वाजम् चित्रमृभवो ददानः। उपनो वाजा अध्वरमृभुक्षा देवा आयातपथिभिर्देवयानैः। यथा यज्ञम् मनुषो विक्ष्वा आसुदधिध्वेरण्वाः सुदिनेष्वह्नाम्। ते वो हृदे मनसे सन्तु यज्ञाजुष्टासो अद्य घृतनिर्णिजोगुः। प्रवः सुतासो हरयन्त पूर्णाः क्रत्वे रक्षाय हर्षयन्त भीताः। त्रिदायम् देवहितम् यथा वस्तोमो वाजारुभुक्षणो ददेवाः। जुह्वे मनुष्मदुपरासु भिक्षु युष्मे स च बृहद्दिवेषु सोमम्। पीवो अश्वाश्वचद्रथा हि भूतायः क्षिप्रावाजिनः सुनिष्काः। इन्द्रस्य सूनो शवसो न पातोऽनुवश्चेत्यग्रियम् मदाय। ऋभुमृभुक्षणो रयिम् वाजे वाजिन्दमयुजम्। इन्द्रस्वन्तम् हवामहे सदा सातममश्विनम्। सेदृभवोऽयमवथ यूयमिन्द्रश्च मर्त्यम्। स देभिरस्तु सनिता मेधसा तासो अर्वता। विनो वाजारुभुक्षणः पथश्चितनयष्टवे। अस्मभ्यम् सूरयस्तुता विश्वा आशास्तरीषणि। तन्नो वाजारुभुक्षण इन्द्रनासत्या रयिम्। समश्वम् चर्षणिभ्य आपुरुषस्तमघत्तये। उतो हि वा अन्दात्रा सन्ति पूर्वाया पूरुभ्यस्त्रसदस्युर्नितोषे। क्षेत्रासान्नरथुर्वरासाङ्घनम् दस्युभ्यो अभिभूतिमुग्रम्। उत वाजिनम् पुरुनिश्चिद्वानन्दधिक्रामुदधुर्विश्ववृष्टिम्। प्रदीप्यम् श्येनम् पृषितत्सु माशुञ्चरकृत्यमर्यो नृपतिन्नशूरम्। यम् सीमनुप्रवते भद्रवन्तम् विश्वः पूरुर्मदति हर्षमाणः। पड्भरगृध्यन्तम् मेधयुन्नशूरम् रथतुरम् वातमिबद्धजन्तम्। यस्मा आरुन्धानो गध्या समत्सु सनुतरश्चरति गोषु गच्छन् आविररुजीको विदथा निचिक्यत्तिरो अरतिम् पर्याप आयोः उतस्मैनम् वस्त्रमथिन्नतायुमनुक्रोशन्ति क्षितयो भरेषु नीचायमानञ्जसुरिन्नश्येनम् श्रवश्चाच्छा पशुमच्च यूथम् उतस्मासु प्रथमः सरिष्यन्निवेवेति श्रेणिभीरथानाम् सृजम् गृह्णानो जन्यो न शुभ्वा रेणुम् रेरिहत्किरणम् ददश्वान् उतस्य वाजी सहुरिरता वा शुश्रूषमाणस्तन्वा समर्ये तुरय्यतेषु तुरयन्द्रजिप्योऽधिभ्रुवोः किरते रेणुमृञ्जन् उतस्मास्य तुञ्जतोरिपद्योर्घायतो अभियुजो भयन्ते यदा सहस्रमभिषीमयोधीर्दुर्वर्तुस्मा भवति भीमरञ्जन् उतस्मास्य पनयन्ति जनाः ज्योतिम् दृष्टिप्रो अभिभूतिमाशोः उतैनमाहुः समिथे वियन्तः परादधिक्रा असरत्सहस्रैः आदधिक्राश्रवसा पञ्चकृष्टेः सूर्य इव ज्योतिषापस्लतान सहस्रसा शतसा वाज्यर्वा पृणक्तुमध्वासमिमावचांसि आशुन्दधिक्रान्तमनुष्टवामदिवस्पृथिव्या उत चक्किराम उच्छन्तेर्मामुषसः सूदयन्तति विश्वानि दुरितानि पर्षन् महश्चर्कर्म्यर्वरः क्रतुप्रादधिक्रावणः पुरुवारस्य वृष्णाः यम् पूरुभ्यो दिवाम् सन्नाग्निम् ददथुर्मित्रावरुणाततुरिम् यो अश्वस्य दधिक्रावणो अकारेत्समिद्धे अग्ना उषसोऽव्युष्टौ अनागसन्तमदितिः कृणोतु समित्रेण वरुणेन सजोषाः दधिक्रावण इष ऊर्जो महो यदमन्महि मरुतान्नाम भद्रम् स्वस्तये वरुणम् मित्रमग्निम् हवामह इन्द्रम् वज्रबाहुम् इन्द्रमिवेदुभये विह्वयन्त उदीराणा यज्ञमुपप्रयन्ताः दधिक्रामुसूदनम् मर्त्याय ददथुर्मित्रावरुणानो अश्वम् दधिक्राम्णो अकारिषञ्जिष्णोरश्वस्य वाजिनाः सुरभिनो मुखाकरत्प्रण आयोंशितारिषत् दधिक्राम्ण इदुनुचक्किराम विश्वा इन्मामुषसः सूदयन्तु अपामग्नेरुषसः सूर्यस्य बृहस्पतेराङ्गिरसस्य जिष्णोः सत्त्वाभरिशोकविशोदुवन्यसच्छ्रवस्यादिश उषसस्तुरण्यसत् सत्यो द्रवोद्रवरः पतङ्गरो दधिक्रावेशमूर्जम् स्वर्जनत् उतस्मास्य द्रवतस्तुरण्यतः पर्णन्नवेरनुवादिप्रवर्धिनाः श्येनस्येव ध्रजतो अङ्कसम्परिदधिक्राव्णः सहोर्जातरित्रतः उतस्य वाजी क्षिपणिन्तुरण्यति ग्रीवायाम् बद्धो अपि कक्ष आसने क्रतुन्दधिक्रा अनुसन्तवे त्वत्पथामङ्कांस्यन्वापनी फणत् हंसश्रुतिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरोणसत् दशद्वरसदृतसद्व्योमसदब्जा गोजारतजा अद्रिजारतम् इन्द्राको वाम् वरुणा सुम्नमापस्तोमो हविष्माम् अमृतो न होता यो वाम् हृदि क्रतुमाम् अस्मदुत्थः पस्पर्शदिन्द्रावरुणा नमस्वान् इन्द्रा आहयो वरुणा चक्र आपी देवो मर्तः सख्याय प्रयस्वान् सहन्ति वृत्रा समिथेषु शत्रो नवोभिर्वा महद्भिः सप्रशृण्वे इन्द्राहरत्नम् वरुणाधेष्ठेत्थानृभ्यश्च समानेभ्यस्ता यदि सखाया सख्याय सोमैः सुतेभिः सुप्रयसा मादयीते इन्द्रायुवम् वरुणादिद्युमस्मिन्नोजिष्ठमुग्रानिमधिष्ठम् वज्रम् यो नो दुरेवो वृकतिर्दभेतिस्तस्मिन्मिमाथामभिभूत्योजाः इन्द्रायुवम् वरुणा भूतमस्याधियः प्रेतारा वृषभेव धेनोः सा नो दुहे यद्यवसेव गत्वी सहस्रधारा पयसा महीगौः तोके हिते तनय उर्वरा सुसूरो दृशीके वृषणश्च पुंस्ये इन्द्रा नो अत्र वरुणास्यातामवोभिर्दस्मा परितज्ञायाम् युवामिध्यवसे पूर्व्याय परिप्रभूति कविशस्वापि ऋषीमहे सख्याय प्रियाय शूरामम् हिष्ठा पितरेव शम्भो तावान्धियोऽवसे वाजयन्ते राजिन्नजग्मुर्युवयोः सुदानो श्रियेण गाव उपसोममस्त्वरिन्द्रम् गिरो वरुणम् मे मनीषाः इमा इन्द्रम् वरुणम् मे मनीषा अग्मन्नुपद्रविणमिच्छमानाः। उपेमस्थुर्जोष्टार इव वस्वो रघ्वीरिव श्रवसो भिक्षमाणाः। अश्व्यस्यत्मना रथ्यस्य पुष्टेर्नित्यस्य राजः पतयस्याम। ताचक्राणा ऊतिभिर्नव्यसीभिरस्मत्रा रायो नियुतः सचन्ताम्। आनो बृहन्ता बृहतेभिरूते इन्द्रजातम् वरुणवाजसातौ। यद्यद्यवः पृतनासु प्रक्रीडान्तस्य वां स्याम सनितार आजेः। मम द्विता राष्ट्रम् क्षत्रियस्य विश्वायोर्विश्वे अमृता यथा नः। क्रतुम् सजन्ते वरुणस्य देवा राजामि पृष्टेरुपमस्य भौरेः। अहम् राजा वरुणो मह्यन्तान्यसूर्याणि प्रथमाधारयन्त। क्रतुम् सजन्ते वरुणस्य देवा राजामि पृष्टेरुपमस्य भौरेः। अहमिन्द्रो वरुणस्ते महित्वोर्वेगभीरे रजसि सुमेके। त्वष्टे एव विश्वा भुवनानि विद्वान् समैरयम् रोदसी धारयम् च। अहमपो अपिन्वमुक्षमाणा धारयन् दिवं सदनऋतस्य। ऋतेन पुत्रो अदितेरृतावो तत्त्रिधातु प्रथयद्विभूम। मान्नरस्वश्वा वाजयन्तो माम् मृताः समरणे हवन्ते। कृणोम्यादिमघवाहमिन्द्र इयर्मिरेणुमभिभूत्योजाः। अहन्ता विश्वा चकरन्न किर्मादैव्यम् सहो वरते अप्रतीतम्। यन्मा सोमा सोममदन्यदुःखोभे भजेते रजसि अपारे। विदुष्टे विश्वा भुवनानि तस्य ता प्रब्रवीषि वरुणाय वेधः। त्वम् वृत्राणि शृण्विषे जघन्वान् त्वम् वृताम् अरिणा इन्द्रसिन्धून्। अस्माकमत्र पितरस्थ आसन् सप्तर्षयो दौर्गृहे बध्यमाने। त आयजन्तत्र सदस्युमस्या इन्द्रन्न वृत्रतुरमर्धदेवम्। पुरुकुत्सादीहि वामदाशद्धव्येभिरिन्द्रावरुणा नमोभिः। अथा राजानन्त्रसदस्युमस्या वृत्रहणम् ददथुरर्धदेवम्। राजा वयम् स सवाम् सोमदेव हव्येन देवायवसेन गावाः। ताम् धेनुमिन्द्रावरुणा युवन्नो विश्वाः धत्तमनपस्फुरन्ति। कौश्रवत्कतमो यज्ञियानाम् वन्दानुदेवः कतमो जुषाते। कस्येमाम् देवीममृतेषु प्रेष्ठाम् हृदि श्रेषामसुष्टुतिम् सुहव्याम्। को मृळातिकतम आगमिष्ठो देवानामुकतमः शम्भविष्ठः। रथङ्कमाहुर्द्रवदश्वमाशूयम् सूर्यस्य दुहिता वृणीत। मक्षो हि स्मा गच्छथ एवतोद्योनिन्द्रो न शक्तिम् परितज्ञायाम्। दिव आजाता दिव्यासु पर्णाकया शचीनाम् भवतः शचिष्ठा। कावाम् भूदुपमातिः कया न आश्विनागमथो हूयमाना। को वाम् महश्चित्तिदसो अभीक उरुष्यतम् माध्वीरस्रान ऊति। उरुवाम् रथः परिनक्षति द्यामायत्समुद्रादभिवर्तते वाम्। मध्वा माध्वे मधुवाम् वृषायन् यत्सेम् वाम् वृक्षो भुरजन्त पक्वाः। सिन्धुर्हवाम् रसया सिञ्चदश्वान् घृणावयो रुषासः परिग्मन्। तदोषु वामजिरम् चेति यानय्येन पते भवथः सूर्यायाः। इहेह यद्वाम् समनापवृक्षे सेयमस्मे सुमतिर्वाजरत्ना। उरुष्यतम् जरितारं कामो नासत्यायुवद्रिक्। तम् वाम् रथम् वयमद्याहुवेम पृथुज्रयमश्विना सङ्गतिम् गोः। यः सूर्याम् वहति बन्धुरायुर्गिर्वाह सम्पुरुतमम् वसूयुम्। युवम् श्रियमश्विना देवताताम् दिवो न पातावनथः शचीभिः। युवोर्वपुरधिवृक्षः सजन्ते वहन्ति यत्ककुहासो रथे एव। को वा मद्याकरते रातहव्य ऊतये वासुतपेयाय वार्कैः। ऋतस्य वा वनुषे पूर्व्याय नमो ये मानो अश्विनाववर्तत। हिरण्ययेन पुरुभूरथेनेमं यज्ञन्ना सत्योपयातम्। पिबा च इन्मधुनः सोम्यस्य रथतो रत्नम् विधते जनाय। आनो यातम् दिवो अच्छा पृथिव्या हिरण्ययेन सुकृता रथेन। मा वा मन्ये नियमन्दे वयन्तः संयद्दतेनाभिः पूर्व्यायाम्। नो नो रयिम् पुरुवीरम् बृहन्तम् दस्रामिमाथामुभयेष्वस्मे। नरो यद्वामश्विना स्तोममामन् सहस्तुतिमादमीढासो अग्मन्। इहेह यद्वाम् समनापवृक्षे सेयमस्मे सुमतिर्वाजरत्ना। उरुष्यतम् जरितारं युवं हश्रितः कामो नासत्यायुवद्रिक्। एषस्य भानुरुदियर्ति युज्यते रथः परिज्मा दिवो अस्य सानवि। वृक्षासो अस्मिन् मिथुना अधित्रयो धृतिस्तुरीयो मधुनो विरप्शते। उद्वाम् वृक्षासो मधुमन्त ईरते रथा अश्वास उषसोऽव्युष्टिषु। अपोर्णुवन्तस्तम आपरेवृतम् स्वा अर्णशुक्रम् तन्वन्त आरजाः। मध्वः पिबतम् मधुपेभिरासभिरुतप्रियम् मधुने युञ्जाथाम् रथम्। आवर्तनिम् मधुना जिन्वथस्पथो धृतिम् वहेथे मधुमन्तमश्विना। हंसासो ये वाम् मधुमन्तो अस्रिधो हिरण्यपर्णा उहुव उषर्बुधाः। उदप्रुतो मन्दिनो मन्दिरिस्पृशो मध्वो न वक्षः सवनानि गच्छथः। स्वध्वरासो मधुमन्तो अग्नय उस्राजरन्ते प्रतिवस्तोरश्विना। यन्निहतहस्तस्तरणिर्विचक्षणः सोमम् सुषाव मधुमन्तमद्रिभिः। आगे निपासो अहभिर्दविध्वतः स्वा अर्णशुक्रम् तन्वन्त आरजाः। सूरश्चिदश्वान्युजान ईयते विश्वाम् अनुस्वधया चेतसस्पथः। प्रवामवोचमश्विनाधियन्धारथस्वश्वो अजरो यो अस्ति। येन सद्यः परिरजांसि याथो हविष्मन्तम् तरणिम् भोजमच्छा। अग्रम् पिबा मधूनाम् सुतम् वा ज्योतिविष्टिषु त्वम् हि पूर्वपा असि। शतेनानो अभिष्टिभिर्नियुत्वाम् इन्द्रसारथिः वायो सुतस्य त्र्यम्बतम्। आवाम् सहस्रम् हरय इन्द्रवायो अभिप्रयाः। वहन्तु सोमपीतये रथम् हिरण्यबन्धुरमिन्द्रवायो स्वध्वरम्। आहिस्थाथो दिविस्पृशम्। अथेन पृथुपाजसा दाश्वाम् समुपगच्छतम्। इन्द्रवायो इहागतम्। इन्द्रवायो अयम् सुतस्तम् देवेभिः सजोषसा पिबतम् दाशुषो गृहे। इह प्रयाणवस्तु वामिन्द्रवायो विमोचनम्। इह वाम् सोमपीतये वायो शुक्रो अयामि ते मध्वो अग्रम् दिविष्टिषु। आयाहि सोमपीतये स्पार्हो देव नियुत्पदा। इन्द्रश्च वायवेषाम् सोमानाम् पीतिमर्हथः। युवाम् भियन्तीन्दवो निम्नमापो न सध्र्यक्। वायविन्द्रश्च शुष्मिणा सरथम् शवसस्पते। नियुत्पन्ता न ऊतय आयातम् सोमपीतये। या वाम् सन्ति पुरुस्पृहो नियुतो दाशुषे नरा। अस्मेता यज्ञवाहसेन्द्रवायो नियच्छतम्। इहि होत्रा अवीता विपो नरायो अर्यः। वायवा चन्द्रेण रथेन याहि सुतस्य पीतये। निर्युवाणो अशस्तेर्नियुत्वाम् इन्द्रसारथिः। वायवा चन्द्रेण रथेन याहि सुतस्य पीतये। अनुकृष्णे वसुधिति ये माते विश्वपेशसा। वायवा चन्द्रेण रथेन याहि सुतस्य पीतये। वहन्तु त्वा मनोयुजो युक्तासो नवतिर्नव। वायवा चन्द्रेण रथेन याहि सुतस्य पीतये। वायो शतम् हरीणा युवस्वपोष्याणाम्। उत वा ते सहस्रिणो रथ आयातु पाजसा। इदम् वा मास्ये हविः प्रियमिन्द्रा बृहस्पति। उक्थम् मदश्च शस्यते। अयम् वाम् परिषिच्यते सोम इन्द्रा बृहस्पति। चारुर्मदाय पीतये। आन इन्द्रा बृहस्पति गृहमिन्द्रश्च गच्छतम्। सोमपा सोमपीतये। अस्मे इन्द्रा बृहस्पति रयिन्धत्तम् शतग्विनम्। अश्वावन्तम् सहस्रिणम्। इन्द्रा बृहस्पति वयम् सुते गीर्भिर्हवामहे। अस्य सोमस्य पीतये। सोममिन्द्रा बृहस्पति पिबतम् दाशुषो गृहे। मादयेथान्तलोकसा। यस्तस्तम्भ सहसा विज्मो अन्तान् बृहस्पतिस्त्रिशतस्थोरवेण। तम् रत्ना सर्षयो दीध्यानाः पुरो विप्रादधिरे मन्द्रजिह्वम्। धुनेतयः सुप्रकेतम् मदन्तो बृहस्पते अभियेनस्ततस्रे। पृषन्तम् सप्रमदब्धमूर्वम् बृहस्पते रक्षतादस्य योनिम्। बृहस्पते या परमापरावरदादरस्पृशो निषेदुः। तुभ्यम् खाता अवता अत्रिदुग्धा मध्वश्चोतन्त्यभितो विरप्शम्। बृहस्पतिः प्रथमम् जायमानो महो ज्योतिषः परमे व्योमन्। सप्तास्यस्तु विजातो रवेण विसप्तरश्मिरथमत्तमांसि। स सुष्टुभासऋक्वता गणेन बलम् रुरोजफलिकम् रवेण। बृहस्पतिरुस्त्रियाहव्यसोदः कनिक्रदद्वामशतीरुदाजत्। एवा पित्रे विश्वदेवाय वृष्णे यज्ञैर्विधेम नमसा हविर्भिः। बृहस्पते सुप्रजा वीरवन्तो वयम् स्यामपतयोरयीणाम्। स इद्राजा प्रतिजन्यानि विश्वा शुष्मेण तस्थावभिवीर्येण। बृहस्पतिं यः सुहृतम् विवर्ति वल्गोयति वन्दते पूर्वभाजम्। स इच्छेति सुधित ओकसि स्वे तस्मा इळा विन्वते विश्वदानीम्। तस्मै विशस्वयमेवानमन्ते यस्मिन् ब्रह्मा राजनि पूर्व एते। अप्रतीतो जयति सन्धनानि प्रतिजन्यान्युतया सजन्या। अवस्य वेयो वरिवः कृणोति ब्रह्मणे राजातमवन्ति देवाः। इन्द्रश्च सोमम् पिबतम् बृहस्पतेऽस्मिन् यज्ञे मन्दसाना वृषण्वसु। आवाम् विशन्विन्दवः स्वाभुवोऽस्मे रयिम् सर्ववीरम् नियच्छतम्। बृहस्पत इन्द्रवर्धतम् नः स चासावाम् सुमतिर्भूत्वस्मे। अभिष्टम् धियोऽधिकृतम् पुरन्धेर्जस्तमर्यो वनुषामरातीः। इति तृतीयाष्टके सप्तमोऽध्यायः।